नमः संस्कृतमित्राणि। अद्य वयं कालिदासस्य खण्डकाव्यं मेघदूतस्य विषये केचन उपयोगिन परीक्षाप्रश्नः उत्तराणि च चर्चां कुर्मः। प्रथमं प्रश्नं पश्यामः। मेघदूतस्य रचनाकारः कः अस्ति? मेघदूतस्य रचनाकारः कः अस्ति? ऑप्शन ए भर्तृहरिः, ऑप्शन बी बाणभट्टः, ऑप्शन सी दण्डी, ऑप्शन डी कालिदासः। सम्यक् उत्तरं किं भवति? ऑप्शन डी कालिदासः। मेघदूतम् अस्ति ऑप्शन ए महाकाव्यम्, ऑप्शन बी खण्डकाव्यम्, ऑप्शन सी गद्यकाव्यम्, ऑप्शन डी चम्पूकाव्यम्। मेघदूतम् अस्ति ऑप्शन ए महाकाव्यम्, ऑप्शन बी खण्डकाव्यम्, ऑप्शन सी गद्यकाव्यम्, ऑप्शन डी चम्पूकाव्यम्। सम्यक् उत्तरं भवति ऑप्शन बी खण्डकाव्यम्। कालिदासेन गीतिमयं काव्यमिदं विरचितम्। ऑप्शन ए हनुमतम्, ऑप्शन बी पवनदूतम्, ऑप्शन सी मेघदूतम्, ऑप्शन डी हंसदूतम्। कालिदासेन गीतिमयं काव्यमिदं विरचितम्। सम्यक् उत्तरं किं भवति? वदतु। सम्यक् उत्तरं भवति ऑप्शन सी मेघदूतम्। खण्डकाव्यं गीतिकाव्यमपि कथयति। खण्डकाव्यं गीतिकाव्यमपि कः कथयति? ऑप्शन ए मैकडोनेल, ऑप्शन बी जॉर्ज फॉस्टन, ऑप्शन सी मैक्स मूलर, ऑप्शन डी सार जोन्स। सम्यक् उत्तरं भवति ऑप्शन ए मैकडोनेल। महाकवि कालिदासः मेघदूतस्य कथानकं कुतः उद्धृतवान्? महाकवि कालिदासः मेघदूतस्य कथानकं कुतः उद्धृतवान्? ऑप्शन ए भागवत पुराणात्, ऑप्शन बी ब्रह्मवैवर्त पुराणात्, ऑप्शन सी वायुपुराणात्, ऑप्शन डी न कोऽपि। सम्यक् उत्तरं भवति ऑप्शन बी ब्रह्मवैवर्त पुराणात्। मेघदूतमिति खण्डकाव्यस्य श्लोकं संख्या भवति। ऑप्शन ए 15,100, ऑप्शन बी 1,विंशत्युत्तरशतम्, ऑप्शन सी उभौ, ऑप्शन सी न उभौ। सम्यक् उत्तरं किं भवति? मेघदूतमिति खण्डकाव्यस्य श्लोकं संख्या भवति। सम्यक् उत्तरं भवति 15,100। मेघदूते यदि पश्यामः च श्लोकसङ्ख्यं भवति 15,100 इति। तदपि भागद्वयम् अस्ति। प्रथमं पूर्वमेघम् अपरम् उत्तरमेघम्। मेघम्। पूर्वमेघ श्लोकसङ्ख्या का अस्ति? पूर्वमेघ श्लोकसङ्ख्या 63। उत्तरमेघ श्लोकसङ्ख्या भवति 52। आहत्य 15,100 श्लोकं भवति मेघदूते। परन्तु मल्लिनाथमतेन श्लोकं संख्या भवति मेघदूते श्लोकसंख्या भवति 1,विंशत्युत्तरशतम्। परवर्ती प्रश्नं पश्यामः। यक्षस्य विरहकथा कस्मिन् ग्रन्थे वर्णितम् अस्ति? यक्षस्य विरहकथा कस्मिन् ग्रन्थे वर्णितम् अस्ति? ऑप्शन ए रघुवंशे, ऑप्शन बी कुमारसम्भवे, ऑप्शन सी शिशुपालवधे, ऑप्शन डी मेघदूते। सम्यक् उत्तरं भवति ऑप्शन डी मेघदूते। कालिदासस्य मेघरूपी दूतस्य कल्पना प्रेरितम् अस्ति। कालिदासस्य मेघरूपी दूतस्य कल्पना प्रेरितम् अस्ति। ऑप्शन ए वेदैः, ऑप्शन बी भागवत पुराणेन, ऑप्शन सी वाल्मीकि रामायणेन, ऑप्शन डी महाभारतेन। सम्यक् उत्तरं किं भवति? वदतु।
सम्यक् उत्तरं भवति वाल्मीकिरामायणेन। गीतिकाव्येषु खण्डकाव्येषु वा सर्वप्रथमं कस्य ग्रन्थस्य गणना भवति? गीतिकाव्येषु खण्डकाव्येषु वा सर्वप्रथमं कस्य ग्रन्थस्य गणना भवति? ऑप्शन ए गीतायाः, ऑप्शन बी गीतगोविन्दस्य, ऑप्शन सी मेघदूतस्य, ऑप्शन डी वाल्मीकिरामायणस्य। कस्य ग्रन्थस्य गणनं प्रथमं भवति? ऑप्शन सी मेघदूतम्। मेघदूतस्य गणना सर्वप्रथम गणना भवति। कस्य काव्यस्य आरम्भः कश्चित् पदेन भवति? कस्य काव्यस्य आरम्भः कश्चित् पदेन भवति? ऑप्शन ए रघुवंशस्य, ऑप्शन बी कुमारसम्भवस्य, ऑप्शन सी मेघदूतस्य, ऑप्शन डी हर्षकाव्यस्य। सम्यक् उत्तरं किं भवति? सम्यक् उत्तरं भवति मेघदूतस्य। कश्चित् कान्ताविरह गुरुणा स्वाधिकारात् प्रमत्तः सापेनास्तं यमितमहिमा वर्षभोग्येण भर्तुः यक्षचक्रजनकतनया स्नानं पुण्योदकेषु स्निग्धछायातरशु वसति रामगिर्याश्रमेषु। अतः सम्यक् उत्तरं भवति मेघदूतस्य। भारतवर्षस्य भौगोलिकस्थानानां वर्णनेन परिपूर्णः ग्रन्थोऽस्ति। ऑप्शन ए मेघदूतम्, ऑप्शन बी अभिज्ञानशाकुन्तलम्, ऑप्शन सी किरातार्जुनीयम्, ऑप्शन डी शिशुपालवधम्। सम्यक् उत्तरं भवति ऑप्शन ए मेघदूतम्। संस्कृतसाहित्ये सन्देशकाव्यस्य अथवा दूतकाव्यस्य प्रारम्भः कुतः भवति? संस्कृतसाहित्ये सन्देशकाव्यस्य अथवा दूतकाव्यस्य प्रारम्भः कुतः भवति? ऑप्शन ए मेघदूतम् इत्यतः, ऑप्शन बी गीतगोविन्दम् इत्यतः, ऑप्शन सी हंसदूतम् इत्यतः, ऑप्शन डी नेमिदूतम् इत्यतः। अतः सम्यक् उत्तरं किं भवति? सम्यक् उत्तरं भवति ऑप्शन ए मेघदूतम् इत्यतः। मेघदूते कः प्रधानरसः? मेघदूते कः प्रधानरसः? ऑप्शन ए वीररसः, ऑप्शन बी अद्भुतरसः, ऑप्शन सी शृङ्गाररसः, ऑप्शन डी विप्रलम्ब शृङ्गाररसः। सम्यक् उत्तरं किं भवति? सम्यक् उत्तरं भवति ऑप्शन डी विप्रलम्ब शृङ्गाररसः। परवर्ती प्रश्नं पश्यामः। केवलं मन्दाक्रान्तछन्दसि निबद्धं काव्यम्। केवलं मन्दाक्रान्तछन्दसि निबद्धं काव्यम्। ऑप्शन ए रघुवंशम्, ऑप्शन बी बुद्धचरितम्, ऑप्शन सी किरातार्जुनीयम्, ऑप्शन डी मेघदूतम्। सम्यक् उत्तरं भवति ऑप्शन डी मेघदूतम्। अलकापुर्याः वर्णनं वर्तते। अलकापुर्याः वर्णनं वर्तते। ऑप्शन ए उत्तररामचरिते, ऑप्शन बी मेघदूतकाव्ये, ऑप्शन सी शिवराजविजये, ऑप्शन डी कुमारसम्भवे। सम्यक् उत्तरं किं भवति? ऑप्शन बी मेघदूतकाव्ये। मेघदूतकाव्ये अलकापुर्याः वर्णनं वर्तते। मेघदूतकथानकस्य मूलस्तोत्रम् अस्ति। मेघदूतकथानकस्य मूलस्तोत्रं किम् अस्ति? ऑप्शन ए ऐतिहासिकम्, ऑप्शन बी कविकल्पितम्, ऑप्शन सी जनश्रुत्याधारितम्, ऑप्शन डी उपर्युक्तेषु न किमपि। सम्यक् उत्तरं किं भवति? ऑप्शन बी कविकल्पितम्। पूर्वोत्तरभागयोः कस्य काव्यस्य विभागः प्रसिद्धः? पूर्वोत्तरभागयोः कस्य काव्यस्य विभागः प्रसिद्धः? ऑप्शन ए रघुवंशस्य, ऑप्शन बी कुमारसम्भवस्य, ऑप्शन सी मेघदूतस्य, ऑप्शन डी किरातार्जुनीयस्य। सम्यक् उत्तरं भवति ऑप्शन सी मेघदूतस्य। वयं सर्वे जानीमः मेघदूतकाव्ये भागद्वयम् अस्ति। प्रथमं पूर्वभागं, द्वितीयम् उत्तरभागम्।
परवर्ती प्रश्नं पश्यामः। मेघदूतमाश्रित्य मल्लिनाथेन विरचिता टीका का अस्ति? मेघदूतमाश्रित्य मल्लिनाथेन विरचिता टीका का अस्ति? ऑप्शन ए संजीवनी, ऑप्शन बी दीपशिखा, ऑप्शन सी नारायणी, ऑप्शन डी भामती। सम्यक् उत्तरं किं भवति? सम्यक् उत्तरं भवति ऑप्शन ए संजीवनी। मेघदूतमाश्रित्य मल्लिनाथेन विरचिता टीका संजीवनी अस्ति। परवर्ती प्रश्नं पश्यामः। मेघे माघे गतं वयः कस्य उक्तिः? ऑप्शन ए मल्लिनाथस्य, ऑप्शन बी राजशेखरस्य, ऑप्शन सी हेमचन्द्रस्य, ऑप्शन डी गोवर्धनाचार्यस्य। मेघे माघे गतं वयः। सम्यक् उत्तरं भवति ऑप्शन ए मल्लिनाथस्य। मेघदूते रीतिः अस्ति। मेघदूते का रीतिः अस्ति? ऑप्शन ए गौड़ी, ऑप्शन बी वैदर्भी, ऑप्शन सी लाटी, ऑप्शन डी पांचाली। सम्यक् उत्तरं किं भवति? ऑप्शन बी वैदर्भी। मेघदूते वैदर्भी रीतिः अस्ति। संस्कृतगीतिकाव्येषु आदिमग्रन्थः कः भवति? संस्कृतगीतिकाव्येषु आदिमग्रन्थः कः भवति? ऑप्शन ए वैराग्यशतकम्, ऑप्शन बी नीतिशतकम्, ऑप्शन सी नाट्यशास्त्रम्, ऑप्शन डी मेघदूतम्। सम्यक् उत्तरं भवति ऑप्शन डी मेघदूतम्। शोकगीतेन ख्यातम्। शोकगीतेन ख्यातम्। ऑप्शन ए रघुवंशम्, ऑप्शन बी नीतिशतकम्, ऑप्शन सी मेघदूतम्, ऑप्शन डी नाट्यशास्त्रम्। सम्यक् उत्तरं भवति ऑप्शन सी मेघदूतम्। परवर्ती प्रश्नं पश्यामः। प्रक्षिप्तान् त्यज्य मेघदूते कति श्लोकः भवति? प्रक्षिप्तान् त्यज्य मेघदूते कति श्लोकः भवति? ऑप्शन ए 22+100, ऑप्शन बी 19+100, ऑप्शन सी 21+100, ऑप्शन डी 15+100। सम्यक् उत्तरं किं भवति? 15+100। मल्लिनाथस्य मते सम्पूर्ण मेघदूते प्रक्षिप्त श्लोकैः सह सम्पूर्ण पद्यानां संख्या अस्ति 21+100। अतः मेघदूते प्रक्षिप्तानां श्लोकानां संख्या 6 भवति। प्रक्षिप्तानां श्लोकानां संख्या 6 भवति। अतः प्रक्षिप्तान् त्यज्य मेघदूते 15+100 श्लोकः भवति। परवर्ती प्रश्न पश्यामः। मेघदूते काव्यशास्त्रीय गुणः। ऑप्शन ए माधुर्यः, ऑप्शन बी प्रासादः, ऑप्शन सी उपर्युक्त उभौ, ऑप्शन डी ओजः। सम्यक् उत्तरं किं भवति? ऑप्शन सी उपर्युक्त उभौ। परवर्ती प्रश्नं पश्यामः। मेघदूतम् अस्ति। ऑप्शन ए खण्डकाव्यम्, ऑप्शन बी गीतिकाव्यम्, ऑप्शन सी दूतकाव्यम्, ऑप्शन डी सन्देशकाव्यम्, ऑप्शन ई सर्वाणि। सम्यक् उत्तरं वदतु। मेघदूतम् अस्ति। सम्यक् उत्तरं भवति ऑप्शन ई सर्वाणि। मेघदूतं खड्गकाव्यं भवति, मेघदूतं गीतिकाव्यं भवति, मेघदूतं दूतकाव्यं भवति, मेघदूतं सन्देशकाव्यमपि भवति। अतः सम्यक् उत्तरं भवति सर्वाणि। मेघदूतस्य नायकः कः?
मेघदूतस्य नायकः कः? ऑप्शन ए यक्षः, ऑप्शन बी कुबेरः, ऑप्शन सी मेघः, ऑप्शन डी सन्देशः। सम्यक् उत्तरं किं भवति? ऑप्शन ए यक्षः। मेघदूतस्य विरहियक्षस्य पुराणेषु किं नाम प्राप्यते? मेघदूतस्य विरहियक्षस्य पुराणेषु किं नाम प्राप्यते? ऑप्शन ए हेममाली, ऑप्शन बी कुमारगंधर्व, ऑप्शन सी विशालाक्षी, ऑप्शन डी विरहदेव। सम्यक् उत्तरं किं भवति? सम्यक् उत्तरं भवति ऑप्शन ए हेममाली। यक्षः कीदृशः नायकः वर्तते? यक्षः कीदृशः नायकः वर्तते? ऑप्शन ए धीरप्रशान्तः, ऑप्शन बी धीरललितः, ऑप्शन सी धीरोदत्तः, ऑप्शन डी धीरोदत्तः। सम्यक् उत्तरं भवति ऑप्शन बी धीरललितः। मेघदूते यक्षस्य भार्यायाः नाम किम्? मेघदूते यक्षस्य भार्यायाः नाम किम्? ऑप्शन ए हेममालिनी, ऑप्शन बी कामाक्षी, ऑप्शन सी विशालाक्षी, ऑप्शन डी मीनाक्षी। सम्यक् उत्तरं किं भवति? ऑप्शन सी विशालाक्षी। यक्षिणी कीदृशी नायिका अस्ति? यक्षिणी कीदृशी नायिका अस्ति? ऑप्शन ए परकीया, ऑप्शन बी अतिप्रगल्भा, ऑप्शन सी स्वकीया, ऑप्शन डी अतिप्रौढ़ा। सम्यक् उत्तरं किं भवति? ऑप्शन सी स्वकीया। यक्षिणी स्वकीया नायिका अस्ति। समीक्षकैः कालिदासस्य अन्तिमः ग्रन्थः कः मन्यते? समीक्षकैः कालिदासस्य अन्तिमः ग्रन्थः कः मन्यते? ऑप्शन ए मेघदूतम्, ऑप्शन बी ऋतुसंहारम्, ऑप्शन सी विक्रमोर्वशीयम्, ऑप्शन डी अभिज्ञानशाकुन्तलम्। कालिदासस्य अन्तिमः ग्रन्थः कः भवति? ऑप्शन डी अभिज्ञानशाकुन्तलम्। कविताकामिनी विलासः कः कथ्यते? कविताकामिनी विलासः कः कथ्यते? ऑप्शन ए माघः, ऑप्शन बी कालिदासः, ऑप्शन सी भारविः, ऑप्शन डी दण्डिः। कविताकामिनी विलासः कः कथ्यते? सम्यक् उत्तरं किं भवति? ऑप्शन बी कालिदासः। भारतीय शेक्सपियर इति उपाधीनां विभूषितः। भारतीय शेक्सपियर इति उपाधीनां विभूषितः। ऑप्शन ए माघः, ऑप्शन बी कालिदासः, ऑप्शन सी भारविः, ऑप्शन डी वाल्मीकिः। सम्यक् उत्तरं किं भवति? ऑप्शन बी कालिदासः। कालिदासस्य प्रथमः नाट्यग्रन्थः कः? कालिदासस्य प्रथमः नाट्यग्रन्थः कः? ऑप्शन ए मालविकाग्निमित्रम्, ऑप्शन बी अभिज्ञानशाकुन्तलम्, ऑप्शन सी ऋतुसंहारम्, ऑप्शन डी विक्रमोर्वशीयम्। सम्यक् उत्तरं किं भवति? कालिदासस्य प्रथमनाट्यग्रन्थः भवति ऑप्शन ए मालविकाग्निमित्रम्। कालिदासस्य अन्तिमनाट्यग्रन्थः कः अस्ति? कालिदासस्य अन्तिमनाट्यग्रन्थः अस्ति अभिज्ञानशाकुन्तलम्। अस्तु, परवर्ती प्रश्नं पश्यामः। कालिदासस्य जन्मस्थानं स्वीक्रियते। कालिदासस्य जन्मस्थानं स्वीक्रियते। ऑप्शन ए वाराणसी, ऑप्शन बी उज्जयिनी, ऑप्शन सी हिमालयक्षेत्रम्, ऑप्शन डी काश्मीर। सम्यक् उत्तरं किं भवति? सम्यक् उत्तरं भवति
ऑप्शन बी, ऑप्शन डी। अत्र उत्तरं द्वयं भवति। कालिदासस्य उपास्यः कः? कालिदासस्य उपास्यः कः भवति? ऑप्शन ए विष्णुः, ऑप्शन बी शिवः, ऑप्शन सी सूर्यः, ऑप्शन डी कालीदेवी। सम्यक् उत्तरं किं भवति? ऑप्शन बी शिवः। कालिदासप्रिया का? कालिदासप्रिया का? ऑप्शन ए रसिका, ऑप्शन बी सुशीला, ऑप्शन सी विलासवती, ऑप्शन डी विद्वत्तमा। उत्तरं भवति ऑप्शन डी विद्वत्तमा। विद्वत्तमा कालिदासस्य पत्नी भवति। अग्रे पश्यामः। कालिदासः कस्य राजाश्रितः कवि? कालिदासः कस्य राजाश्रितः कवि? ऑप्शन ए विष्णुवर्धनस्य, ऑप्शन बी सिंहवर्धनस्य, ऑप्शन सी विक्रमादित्यस्य, ऑप्शन डी यशवर्मणः। सम्यक् उत्तरं किं भवति? ऑप्शन सी विक्रमादित्यस्य। उपमालङ्कारः प्रयोगे कः कविः प्रसिद्धः? उपमालङ्कार प्रयोगे कः कविः प्रसिद्धः भवति? ऑप्शन ए श्रीहर्षः, ऑप्शन बी कालिदासः, ऑप्शन सी माघः, ऑप्शन डी वाल्मीकिः। उत्तरं किं भवति? ऑप्शन बी कालिदासः। प्रवर्ति प्रश्नं पश्यामः। कालिदासः नास्ति। कालिदासः नास्ति। ऑप्शन ए नाटककारः, ऑप्शन बी कथाकारः, ऑप्शन सी खण्डकाव्यकारः, ऑप्शन डी महाकाव्यकारः। सम्यक् उत्तरं किं भवति? ऑप्शन बी कथाकारः। कालिदासः कथाकारः नास्ति। लघुत्रयः कर्ता कः? लघुत्रयः कर्ता कः भवति? ऑप्शन ए भासः, ऑप्शन बी माघः, ऑप्शन सी कालिदासः, ऑप्शन डी बाणभट्टः। सम्यक् उत्तरं किं भवति? ऑप्शन सी कालिदासः। लघुत्रयी भवति। लघुत्रयी भवति कुमारसम्भवम्, कुमारसम्भवम्, रघुवंशम्, मेघदूतम्। मेघदूतम्। अस्तु। अस्त्युत्तरस्यां दिशि देवतात्मा डैश इति कस्य उक्तिः? अस्त्युत्तरस्यां दिशि देवतात्मः डैश इति कस्य उक्तिः? ऑप्शन ए कालिदासः, ऑप्शन बी माघः, ऑप्शन सी भासः, ऑप्शन डी दिवाकरः। सम्यक् उत्तरं भवति ऑप्शन ए कालिदासः। दुष्यन्तशकुन्तलं वृत्तान्तं केन न वर्णितम्? दुष्यन्तशकुन्तलं वृत्तान्तं केन न वर्णितम्? ऑप्शन ए व्यासेन, ऑप्शन बी कालिदासेन, ऑप्शन सी कृष्णद्वैपायनेन, ऑप्शन डी त्रिविक्रमभट्टेन। सम्यक् उत्तरं किं भवति? सम्यक् उत्तरं भवति त्रिविक्रमभट्टेन। अग्रे पश्यामः। कश्चिदित् पदेन कालिदासः कं काव्यं कृतवान्?
कश्चिदिति पदेन कालिदासः कं काव्यं कृतवान्? ऑप्शन ए रघुवंशम्, ऑप्शन बी मालविकाग्निमित्रम्, ऑप्शन सी मेघदूतम्, ऑप्शन डी अभिज्ञानशाकुन्तलम्। वयं सर्वे जानीमः कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः शापे न्यस्तं गमितमहिमा वर्षभोग्येन भर्तुः। अतः उत्तरं भवति मेघदूतम्। अस्ति कश्चित् वाग्विशेषः इत्यस्य वक्ता कः? अस्ति कश्चित् वाग्विशेषः इत्यस्य वक्ता कः? ऑप्शन ए वाल्मीकिः, ऑप्शन बी कालिदासः, ऑप्शन सी विद्वत्तमा, ऑप्शन डी अश्वघोषः। उत्तरं भवति ऑप्शन बी कालिदासः। कालिदासस्य श्वशुररूपेण प्राप्यते अभिधानमिदम्। कालिदासस्य श्वशुररूपेण प्राप्यते अभिधानमिदम्। ऑप्शन ए मयूरकविः, ऑप्शन बी सोढळः, ऑप्शन सी शारदानन्दः, ऑप्शन डी शारदातनयः। उत्तरं भवति शारदानन्दः। राजशेखरः कति कालिदासम् उक्तवान्? राजशेखरः कति कालिदासम् उक्तवान्? ऑप्शन ए एकः, ऑप्शन बी द्वे, ऑप्शन सी त्रयः, ऑप्शन डी चत्वारः। सम्यक् उत्तरं किं भवति? ऑप्शन सी त्रयः। कालदृष्ट्या कालिदासस्य रचनानाम् उचितः क्रमः वर्तते। कालदृष्ट्या कालिदासस्य रचनानाम् उचितक्रमः वर्तते। ऑप्शन ए मेघदूतं, रघुवंशम्, अभिज्ञानं, ऋतुसंहार, कुमारसम्भवम्, मालविकाग्निमित्र, विक्रमोर्वशीय। ऑप्शन बी ऋतुसंहार, कुमारसम्भव, मालविकाग्निमित्रं, विक्रमोर्वशीयं, मेघदूतं, रघुवंशम्, अभिज्ञानम्। ऑप्शन सी मालविकाग्निमित्रं, ऋतुसंहार, कुमारसम्भवम्, विक्रमोर्वशीयं, मेघदूतं, रघुवंशम्, अभिज्ञानम्। ऑप्शन डी ऋतुसंहार, कुमारसम्भव, मेघदूतं, रघुवंशम्, अभिज्ञानं, विक्रमोर्वशीयं, मालविकाग्निमित्रम्। सम्यक् उत्तरं किं भवति? सम्यक् उत्तरं भवति ऑप्शन बी ऋतुसंहार, कुमारसम्भव, मालविकाग्निमित्र, विक्रमोर्वशीयं, मेघदूतं, रघुवंशम्, अभिज्ञानम्। अनावृतकपाटं द्वारं देहि इदं कथनमस्ति? अनावृतकपाटं द्वारं देहि इदं कथनमस्ति। ऑप्शन ए कालिदेव्यः, ऑप्शन बी शारदातनयस्य, ऑप्शन सी विद्वत्तमायाः, ऑप्शन डी कालिदासस्य। सम्यक् उत्तरं किं भवति वदतु? ऑप्शन डी कालिदासस्य। अन्तिमप्रश्नं पश्यामः। मेघदूते यक्षगृहस्य सम्मुखे को वृक्षः आसीत्? मेघदूते यक्षवृक्षस्य सम्मुखे को वृक्षः आसीत्? ऑप्शन ए मन्दारवृक्षः, ऑप्शन बी वटवृक्षः, ऑप्शन सी अश्वत्थवृक्षः, ऑप्शन डी आम्रवृक्षः। सम्यक् उत्तरं किं भवति? ऑप्शन ए मन्दारवृक्षः।